गणेशपुराणं क्रीडाखण्ड 62तमोऽध्यायः। देवान्तकस्य नगरात् पलायनम्। कवच रौद्रकेतोस्तु या भार्या शारदाख्या द्विजस्य सा विदर्भ्यामुपविष्टा सा सखीभिः कौतुकान्विता। नरान्तकस्य च शिरो कस्मात्ताभिर्दधर्षः पतितं प्राङ्गणे कर्णकुण्डलाभ्यां विराजितम्। नादयत् पत्तनं सर्वं शिखरं पार्वतं यथा श्यामलं हिमसंसृष्टं विशोभं कमलं यथा। बिभ्यतो रौद्रकेतुश्च शारदाघातविह्वला सावधानो ददृशतो रुदतस्म भृशं तदा। लुण्ठतस्म धरण्यां तौ ताडयन्तौ च वक्षसि मूर्छमावापतुर्भौ मूर्तादिव चेतना। माता शुशोच तदा हृदि स्याप्यत तच्चिरः चक्रन्दे विह्वला सा गौर्मृतवत्स यथा भृशम्। शारदोवाच वीरश्रिया व्याप्ततनुरणायैव समुत्सुकः प्रोक्तवान् न हि किञ्चिन्मामिदानीं गिरमाहर। क्व गतपूर्वकायस्ते शिरसैव समागतः एकाकी कथमायातः क्व ते सैन्यं महत्तरम्। क्व ते जलधरायासांश्चत्रचामरधारिणः यं दृष्ट्वा वरकामिन्यो म्लायन्ते विरहाग्निना। स कथं म्लानतां यातो रवीरस्तानुगो यथा किं मया ह्यपराधं ते पित्रा वा वत्सलेन च। किमर्थं वदसेनैव रुददश्रु प्रमार्जनः परार्ध्यास्तरणोपेते मञ्चकस्वापतत्परः। क्वेदानीं परिसुप्तोऽसि खिद्यते मे मनोभृशम् विना भूतो त्वया नेषा वास्यं सन्दर्शयितुं सुत। कवच शारदाया शुचं श्रुत्वा रौद्रकेतु शुशोचः विना वृत्तान्तकथनात् क्व गतोऽसि प्रियात्मज। प्रत्यहं सर्ववृत्तान्तं चात्तं भाविनमेव च संश्रावयसि स्वस्थानम् इदानीं किन्न भाषसे। यदि त्वं सम्मुखे युध्यन् धरापूतो दिवं गतः मामपृच्छ्य च मां त्यक्त्वा कथं त्वं परिजग्मिवान्। कथं त्वया कृता पित्रोः पुत्रता शत्रुतापि च यदा त्वं सेवककरात् खड्गं गृह्णासि स्वं करे तदा सपर्वतवनां सस्वर्गा कम्पते च भूः सक्केन पतितो मह्यां न जाने कालपर्ययम्।
दैवं ये बलवल्लोके पौरुषं तु निरर्थकम् भूषणं मम वंशस्य लोकस्य च गतं क्व नो लोकस्यापि च यः कालः पञ्चास्योरिगजस्य यः स कथं त्वं द्विधा भूत वाताहत इव द्रुमः प्रतापसवितराजन् स्थूलदाहुताशनः कवच एवं नानाविधं शोकं रौद्रकेतुश्च शारदा कृत्वा मूर्धानमादाय देवान्तकमगच्छत भद्रासनात् समुत्थाय त्वरया तथाविधो दृष्ट्वा कण्ठं समालिङ्ग्य रुरोदावरजं तदा तत्परिवारभूताये दैत्यकालयमोपमाः रुरुधु सुस्वरं तत्र दृष्ट्वा नारान्तकं शिरः मातुर्हस्ताच्चिरो गृह्य तत्स्वे हृदि निधाय च चक्रन्द कुररीवासो भ्रातृस्नेहेन दुःखितः देवान्तकवच समं भुक्तं समं पीतं क्रीडितं सुप्तमुत्थितं समं तप्तं समं जप्तं क्व गतोऽसि विहाय माम् यस्य ते दर्शनान्मर्त्याः सुरायान्ति दिशो दश स कथं निहतकेन दुष्टेन च बलीयसा रसातलं चैव तवैव च निवेदितम् विहाय मां कथं स्वर्गं गतोऽसि भ्रातृवत्सल यस्य जाघोषमाकर्ण्य कम्पते स्म चराचरम् असङ्ख्याता नृपा यस्य साम्ने द्वारगता बभूव स कथं पितरौ हित्वा गतश्च सुन्दरां स्त्रियम् एवं तत्क्रन्दनं श्रुत्वा वीरलोका समाययुः हेतुभिर्वारयामासुर्बलाद्धृत्वा तु तत्करैः जनावोचुः न वीरा परिशोचन्ति वीरे युद्धे हते नृप निघ्नन्ति तं बलात् गत्वा येनासो निहतो भवेत् मृत्युस्तु सर्वजन्तूनां सह देहेन जायते सोऽद्यवर्षशतेनापि भविष्यति न संशयः स्वस्य वाण्यस्य वा राजस्तत्र का परिदेवना श्रुत्वा वाक्यं तु लोकानां तदा देवान्तकोऽसुरः सावधानमना भूत्वा पितरो प्राह धर्मवेत् मा शोचतमहं यामि ग्रसितुं तं निजं रिपुम् वदतं क्व निवासोऽस्य येन बन्धुहतो मम तं हत्वा सुखमेष्यामि बन्धुं यास्यामि वा मृतः मम भ्रूभङ्गमात्रेण कम्पते भुवनत्रयम् मयि क्षुब्धे तु कस्त्राता लोकानां पितरौ यतः कवच श्रुत्वा देवान्तकवचः आश्वस्तौ तावुभौ तदा
शोकसागरमग्नौ तावद्धतौ तेन वाक्यतः उचतु परमं वाक्यं ज्येष्ठपृष्ठौ सविस्तरम् काशीराजेति विख्यातो राजा परमधार्मिकः वैवाहिको महोत्साहस्तद्गृहे समापद्यत आकारिता सर्वजनाः कश्यपस्यात्मजोऽपि च स बाल एव बलवान् विनायक इति स्मृतः तेन मार्गे हतो भ्राता धूम्राक्षो मम पुत्रक तस्य प्रत्याम्नाय कृते प्रेषिता वीरसम्मताः धावमानाययुस्ते च सहस्रार्धं निशाचराः सप्तवर्षेण ते सर्वे नाशिता मुनिसूनुना तेषां प्रत्याम्नाय कृते स्वयं यातो नरान्तकः अनेकशस्त्रसम्पन्नश्चतुरङ्गबलान्वितः एकोऽपि नागतस्तस्मात् कस्माद्ददृशे शिरः शोकं कृत्वा तव पुरा आनीतं तच्चिरोधुना कवच इति तद्वाक्यम् आकर्ण्य चकम्पे रक्तलोचनः देवान्तकश्चोदतिष्ठत् ग्रसन्निव जगत्त्रयम् वाच गर्वमोहेन पितरं वेगवत्तरम् कालं हनिष्ये किलग्नम् न्युब्जां पृथ्वीं विधाय च करिष्ये क्रोधदृष्ट्यैव ब्रह्माण्डं भस्मसात्क्षणात् इत्युक्त्वा श्वेडितं कृत्वा जगतीं कम्पयन्निव देवाधिकारे दैत्यास्तान् सर्वान् आजुहाव च नत्वा तौ पितरौ वाक्यं प्रोचे देवान्तकस्तदा इदानीं मुनिपुत्रं तम् आनयिष्यामि सत्वरम् सहैव तेन दास्यामि मूर्ध्न्यस्य च धनञ्जयम् एवमुक्त्वा बलात् सर्वे उड्डीय सहसा च ते देवान्तकोऽप्यसङ्ख्याता विहङ्गा इव शीघ्रगाः काशीराजपुरीं प्राप्य वेष्टयेयुः समन्ततः कोलाहलो महानासीत् रजसाच्छादिता दिशः न प्रकाशो रवेरासीत् पौराश्च चक्रुषुर्भृशम् नरान्तके हते द्वित्रिदिवसानैव यद्गताः तत्कथं पुनरायातः प्रलयोऽत्र जनापहः कोऽयं प्रचण्डदेहेन दुष्प्रेक्ष्यो वै समागतः क्षमकालं कलयितुं भक्षितुं वा जगत्त्रयम् दैत्यानां परीक्षा जाताः प्रेषिता दैत्यपुङ्गवाः हतास्ते नाथ ते सर्वे गन्तुं मार्गो न विद्यते एवं तदस्तु पौरेषु तावधूताः समागताः काशीराजं कथयितुं देवान्तकसमागमम् काशीराजं कथयितुं देवान्तकसमागमम् इति श्रीगणेशपुराणे क्रीडाखण्डे नगरी निरोधो नाम 62तमोऽध्यायः।